नमः सभाभ्यः सभापतिभ्यश्च वो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। अयिमान्याः सत्रस्यास्य आध्यक्ष्यं समलङ्कुर्वाणाः गुरुस्थानीयाः आचार्याः स्वामिनाथशास्त्रिवर्याः एवं वेद्याम् उपस्थिताः विद्वांसः तथैव सभायां समुपस्थिताः सर्वे च ज्ञानवयोवृद्धाः बान्धवाः। इदानीं पूर्वमीमांसाशास्त्रे ईश्वरः इत्यस्मिन् विषये यथामति यथा कालञ्च किञ्चित् प्रस्तूयते। यद्यपि पूर्वमीमांसाशास्त्रसम्मत ईश्वर निर्वचनं नातीव सुलभं, यतः तत्र कारणमपि वर्तते अथवा कारणान्यपि वर्तन्ते। मीमांसकाः सर्वज्ञः सर्वशक्तः कर्माध्यक्षः कालान्तरभावी फलदाता इत्यादि रूपेण विशिष्य ईश्वरं नाङ्गीकुर्वन्ति। अत एव अस्माकम् ईश्वरनिर्वचनं कश्चन क्लेशजनकम् इति। आस्तिकसमाजेपि मीमांसकानां सिद्धान्तविषये तथा मनसि न रोचते, यतः अस्माकं जन्मशः प्राप्तः कश्चन संस्कारः दृढतया वर्तते। अतः इदानीम् आस्तिकसमाजे वयं पश्यामः, आस्तिकाः वयं प्रतिनित्यं पूजां कुर्मः, नादशब्दमयीं घण्टाम् इत्यादिना अथवा कुर्वे घण्टानादम् इत्यादिना अस्माभिः पूजारम्भः क्रियते। सामान्यतः यदा घण्टानादः इत्यारभ्यते कर्म तदा आगमशास्त्रस्य सम्पर्कः जातः। न केवलं परिशुद्धं वैदिकम् अथवा वैदिकं कर्म स्मार्तं यदि पश्यामः, होमहवनादिकं क्रियते, शान्त्यादिकं, तत्रापि कलशस्थापनं क्रियते, देवता आवाहनं क्रियते। यदा कलशस्थापनम् इति कथ्यते आगमशास्त्रस्य, एवं यदा आवाहनम् इत्यादि क्रियते मन्त्रशास्त्रस्य वा सम्पर्कः जातः। केवलं परिशुद्ध वैदिकं कर्म इत्येवम् अस्माकं समाजे क्वचिदेव दृश्यते। दर्शपूर्णमास ज्योतिष्ठोम अग्निहोत्रादिषु तादृशं कर्म अनुष्ठातारः अत्यन्तं विरलाः, विरलेष्वपि विरलाः। अतः यदि ईश्वरं नाङ्गीकुर्मः इति वदामः, इमे मीमांसकाः भगवद्विद्वेषिणः इत्ययम् अभिप्रायः समाजे वर्तते। किन्तु ईश्वरः इति नास्ति चेदपि ईश्वरत्वं नाङ्गीक्रियते। ईश्वरस्य अस्तित्वविषये एव ईश्वरः इति पदं न प्रयुज्यते इति चेदपि ईश्वरत्वम् अथवा तस्य अस्तित्वं देवतात्वं नाङ्गीक्रियते। धर्मेण पापमपनुदति धर्मे सर्वं प्रतिष्ठितम् इत्यादि वेदवाक्यैः धर्मस्य पापनाशकत्वं जगदुत्पत्तिस्थितिकारणत्वं च प्रतिपादितम्। तादृश धर्मविवेचनार्थं प्रवृत्तम् इदं मीमांसाशास्त्रम्। मीमांसासूत्रकारः भगवान् जैमिनिरपि पूर्वमीमांसाशास्त्रारम्भे
ಅಥಾತೋ ಧರ್ಮಜಿಜ್ಞಾಸಾ ಇತ್ಯನೇನ ಸೂತ್ರೇಣ ಧರ್ಮಜಿಜ್ಞಾಸಾಂ ಪ್ರತಿಜ್ಞಾಯ ತತ್ರ ಚ ದ್ವಿತೀಯೇ ಸೂತ್ರೇ ಧರ್ಮಲಕ್ಷಣಂ ಏವಮಾಹ ಚೋದನಾಲಕ್ಷಣೋ ಅರ್ಥೋ ಧರ್ಮಃ ಇತಿ ಏವಂಚ ವೇದಬೋಧಿತಶ್ರೇಯಸ್ಸಾಧನತಾಕಃ ಧರ್ಮಃ ಇತಿ ಧರ್ಮಲಕ್ಷಣಂ ಪರಿಷ್ಕೃತ್ಯ ತಲ್ಲಕ್ಷ್ಯತ್ವೇನ ಯಾಗಾದಿರೇವ ಧರ್ಮಃ ಇತ್ಯಾಹ. एवञ्च यागादिरेव धर्मः इति कथनेनैव ज्ञायते स एव जगतः सृष्टिस्थित्यादि कर्ता इति. स च धर्मः कीदृशः इत्युक्तौ यागादिरेव इत्यनेन सूचना प्रदत्ता. एवञ्च तर्हि ईश्वरस्य अङ्गीकारः नास्ति तर्हि इमे मीमांसकाः तर्हि भगवद्विद्वेषिणः इत्यपि कश्चन अभिप्रायः स्यात् अथवा क्वचिद् वर्तते. किन्तु ईश्वरोपि कश्चन देवताविशेषः इत्यत्र नास्ति विप्रतिपत्तिः. यैः ईश्वरः अङ्गीकृतः तैरपि ईश्वरस्य देवतात्वम् अङ्गीक्रियते. एवञ्च मीमांसाशास्त्रे ईश्वरस्य ईश्वरत्वेन वा जगत्कर्तृत्वेन वा करचरणादिविशिष्ट शरीरित्वेन वा अङ्गीकारः नोपलभ्यते. अथवा अन्यैः अनुमानप्रमाणादिना यः ईश्वरः अङ्गीकृतः तादृशः ईश्वरः नाङ्गीकृतः इत्येव. स च सर्वज्ञः सर्वशक्तः स एव जगतः कर्ता इत्यादि विषये अस्ति विप्रतिपत्तिः. यथा मानमेयोदये अस्मिन् विषये कश्चन विचारः विमृष्टः. तत्र अनुमानप्रमाणसिद्धः ईश्वरः निराकृतः. नापि ईश्वरारब्धं जगत् वेदव्यतिरेकेण ईश्वरसद्भावे प्रमाणाभावात् इति तदीयं वचनम्. अस्तु वेदादेव ईश्वरसिद्धिः इति चेन्न. वेदानामपि ईश्वरकर्तृकत्वं साधयतां वेदप्रामाण्याद् ईश्वरसिद्धिः ईश्वरप्रामाण्याच्च वेदसिद्धिः इति अन्योन्याश्रयचक्रकयोः प्रसङ्गात् इत्युक्तम्. एवमत्र अनुमानप्रमाणसिद्धं ईश्वरं निराचक्रुः. अनन्तरञ्च इत्थं निरस्ते परमते स्वपक्षस्थापनार्थम् अनुमानमुच्यते. क्षित्यादयः कर्तृशून्याः शरीरजन्यत्वाभावात् आत्मवत् इत्यादिना स्वपक्षे प्रमाणानि प्रतिपादितानि. अपि च सिद्धेपि ईश्वरे कर्तरि कथं भवन्मते सकलकालदेशेषु तुल्यतया प्रवृत्तयोः विद्वेषादि कारणरहितयोः ईश्वरेच्छाप्रयत्नयोः कदाचित् कार्योत्पत्तिविघटनहेतुतया तत्कारणानां परस्परोपसर्पणहेतुत्वं तत्तद्भोगादिकृत तत्तच्चेतनगत तत्तदृष्टपरिपाकवशात् इति चेत् तर्हि तेनैव कारणानां परस्पर उपसर्पणादिसिद्धेः किम् ईश्वरपरिकल्पना व्यसनेन इति सिद्धस्तार्किकेश्वरनिरासः. वैदिकेश्वरः परमकारुणिकः पुनः अस्माकम् अनुगुण एव इत्युपसंहृतम्. यद्यपि अत्र अनुमानप्रमाणादिसिद्धः ईश्वरः निराकृतः किन्तु वैदिकेश्वरः परमकारुणिकः अस्माकम् अनुगुण एव इत्युक्तं. तथापि स च वैदिकेश्वरः कीदृशः इति तत्र स्वरूपं न निर्दिष्टम् अस्ति. अत्र वैचित्र्यं. वैदिकेश्वरः परमकारुणिकः पुनः अस्माकम् अनुगुणमेव इत्युपसंहृतं. वैदिकेश्वरः परमकारुणिकः इति कथनेपि सः कः इति निर्देशः न कृतः. किन्तु अत्र वैदिकेश्वरस्वरूपम् एवम् अनेन पूर्वोत्तरभाग
कथनेन दर्शनेन च अस्माभिः निर्णेतुं शक्यते यतः तत्तद्भोगादिकृत तत्तच्चेतनगत तत्तददृष्टपरिपाकवशात् कारणानां परस्पर उपसर्पणादिसिद्धेः इति कथनेन यागादि कर्मजन्य तत्तदात्मनिष्ठ अपूर्वस्यैव फलजनकत्वम् अथवा कार्यजनकत्वम् इति गम्यते। पूर्वं यदि ईश्वरः नाङ्गीक्रियते तर्हि कार्यकारणानां परस्पर उपसंहारः परस्परसम्बन्धः कथं भवेत्? ईश्वरः नास्ति चेत् इत्युक्तौ इदं वक्तव्यम् इति सूचितं तत्तद्भोगादिकृत तत्तच्चेतनगत तत्तददृष्टपरिपाकवशात् इति तेन एवम् अवगम्यते तत्तदात्मगत तत्तददृष्टगत परिपाकवशात् इत्युक्तौ अपूर्वपदवाच्यः यः अदृष्टविशेषः तत्तदात्मनिष्ठः तेन इव कार्यं सिद्ध्यति इत्युक्तौ तदेव कारणं जगतः अथवा प्रपञ्चस्य यत् कारणं भवति तदेव तत्तद्भोगादिकृत तत्तज्जीवगतः यः अदृष्टविशेषः तदेव कारणम् इति सूच्यतया अत्र कथितं भवति। तेन ईश्वरस्य फलजनकत्वं वा जगत्कर्तृकत्वं वा असिद्धं भवति। कर्मणामेव फलजनकत्वम् अत्र ईश्वरस्य अंगत्वं तु अस्ति एव। कर्मणां फलजनकत्वम् इति कथनेपि तर्हि ईश्वरस्य अथवा देवताविशेषस्य सम्बन्धः नास्ति वा इत्युक्तौ कर्मशेषत्वं तु अस्ति एव। अतः तद्वारा ईश्वरसम्बन्धः भवेदेव। एवमेव सर्वज्ञवादः मीमांसकानां न सम्मतः। तर्हि स च ईश्वरः सर्वज्ञः सर्वशक्तः स एव जगत्कर्ता इत्यादि यः वादः वर्तते सः मीमांसकसम्मतः नास्ति। यतः श्लोकवार्तिके सर्वज्ञवादः निराकृतः। तत्र श्लोकवार्तिकस्य अयं भागः भवति चोदनासूत्रे अवश्यं हि तत् पुरुषेण ज्ञातुं ऋते वचनात् इति भाष्यवचनं। भाष्यकारेण शबरस्वामिना वेदवाक्यं विना कश्चन अर्थः अलौकिकः अतीन्द्रियश्च कश्चन अर्थः ज्ञातुं न शक्यते इति कथनसन्दर्भे भाष्यकारैः उक्तम् अशक्यं हि तत् पुरुषेण ज्ञातुं ऋते वचनात् इत्युक्तम्। अस्य भाष्यवाक्यस्य विवरणावसरे अयमंशः भट्टपादैः विमृष्टः। यदि षड्भिः प्रमाणैः स्यात् सर्वज्ञः केन वार्यते इति। मीमांसकैः षट्प्रमाणानि अङ्गीकृतानि। यदि षड्भिः प्रमाणैः यदि कश्चन सर्वं ज्ञातुं शक्नोति तर्हि सर्वज्ञत्वं सिद्धमेव। तद् केन वा वारयितुं शक्यते इत्युक्त्वा यो हि षड्भिः प्रमाणैः सर्वं जानाति सः धर्माधर्मावपि वेदेन जानन् न चोदनैव इत्यवधारणं विरुणद्धि इति न निराकर्तव्य इति। यदि षड्भिः प्रमाणैः सः षड्भिः सर्वं जानाति यथा वेदेन धर्माधर्मो ज्ञायेते तद्वत् तैरेव प्रमाणैः धर्माधर्मावपि सः ज्ञातुं शक्नोति। अस्तु एकेनैव सर्वं जानाति इति कैश्चित् कल्पितः सोऽपि तुच्छत्वादेव न निराकर्तव्यः इत्यग्रे उक्तम्। यदि बुद्धः सर्वज्ञः इति बौद्धमतस्य निराकरणावसरे अयं प्रसङ्गः। यदि सः एकेनैव प्रमाणेन सर्वं जानाति षट्प्रमाणानि अनपेक्षितानि सः सर्वज्ञः इति। यदि एकेनैव प्रमाणेन सर्वं जानाति तर्हि चक्षुषा रसादीनपि सः ज्ञातुं शक्नोति इत्ययम् अंशः तत्र सर्वज्ञखण्डन सन्दर्भे आक्षिप्तः। एकेन तु प्रमाणेन सर्वज्ञो येन कल्प्यते नूनं स चक्षुषा सर्वान् रसादीन् प्रतिपद्यते। चक्षुषा
रसादीनपि सः प्रतिपद्यते। यो हि एवं विधं सर्वज्ञं कल्पयति सः स्वयं तावत् चक्षुषा रसादीन् जानाति। इतरथा कथं स्वभावनियमं जानन् अविषये सर्वार्थे प्रत्यक्षस्य अन्यस्य वा प्रवृत्तिम् अध्यवस्येत्। सः स्वभावनियमं जानन् चक्षुषः द्रव्यस्वरूप अवगमने एव सामर्थ्यं, श्रोत्रेन्द्रियस्य शब्दग्रहणे एव सामर्थ्यम् इति स्वभावनियमं जानन् यदि सर्वमपि एकेन इन्द्रियेण अथवा एकेन साधनेन जानाति सः अविषये सर्वार्थे प्रत्यक्षस्य अन्यस्य वा प्रवृत्तिं कथम् अध्यवस्येत् इति। यज्जातीयैः प्रमाणैस्तु यज्जातीयार्थदर्शनं भवेदिदानीं लोकस्य तथा कालान्तरेप्यभूत् इति अनुमानमपि तत्र प्रदर्श्यते। इदानीं येन इन्द्रियेण अथवा येन प्रमाणेन यत् अवगम्यते तादृशं ज्ञानम् अथवा तादृशसाधनकरणत्वं पूर्वमपि आसीत्। इदानीं श्रोत्रेन्द्रियेण शब्दः गृह्यते इत्युक्तौ कालान्तरेपि शब्दः श्रोत्रेन्द्रियेण इव गृहीतः न तु चक्षुरिन्द्रियेण इत्येवं भवेदिदानीं लोकस्य तथा कालान्तरेप्यभूत्। एवं अद्यत्ववदेव कालान्तरेपि प्रमाणस्वभावो नान्यादृशः इति। सर्वज्ञो दृश्यते तावन्नेदानीम् अस्मदादिभिः इति अन्ते उपसंहृतम्। सर्वज्ञो दृश्यते तावन्नेदानीम् अस्मदादिभिः इति सर्वज्ञनिराकरणं कृतम्। अपि च तत्र प्रसङ्गवशात् एवम् उक्तम्, अयं सर्वज्ञः इति कथं ज्ञायते? इदानीं कश्चन पुरुषः अस्ति अथवा बुद्ध अनुयायिभिः बुद्धः सर्वज्ञः तदुक्तत्वात् प्रमाणम् इत्युक्तं। बुद्धः सर्वज्ञः इति असर्वज्ञेन कथं ज्ञातुं शक्यते? यदि अयं सर्वज्ञः इति यदि ज्ञायते सोऽपि सर्वज्ञेव स्यात्। कथं तावत् असर्वज्ञः ससर्वज्ञं विजानीया इत्यादि तत्र विचारः कृतः। यदि सोऽपि सर्वज्ञः स्यात् तर्हि अनेके सर्वज्ञाः स्युः, एक एव सर्वज्ञः इति न स्यात्। यदि एक एव सर्वज्ञः तर्हि अन्येन असर्वज्ञेन सः सर्वज्ञः इति ज्ञातुं न शक्यते। तदानीं सर्वज्ञस्य वचनं वर्तते तदेव प्रमाणम् इति वक्तव्यं। तदानीं पुनः अन्योन्याश्रयः। तस्य सर्वज्ञत्वे तस्य आगमप्रमाणं प्रमाणं, तस्य आगमस्य प्रमाणत्वे तस्य सर्वज्ञत्वं प्रमाणं। सर्वज्ञोच्चरितत्वात् आगमः प्रमाणम्, आगमबोधितत्वात् सः सर्वज्ञः इति पुनः तत्रापि अन्योन्याश्रयप्रसङ्गः इति सर्वज्ञवादः तत्र मीमांसकैः अथवा भट्टपादैः निराकृतः। मीमांसकमते धर्म एव जगदुत्पत्तिस्थित्यादिरूपेण सर्वस्यापि कारणं भवति। तद् बौद्धसम्मतः आगमः तावदेव, बौद्धसम्मतः स्मृतिः इत्यर्थः। तत्तु बौद्ध तद् अनुयायिभिः तस्य आगमशब्देन व्यवहारः क्रियते। तत्र धर्मे सर्वं प्रतिष्ठितम् इत्यादि श्रुत्या तत् सूचितं। स च धर्मः मीमांसकमते यागादिरेव। देवतोद्देशेन द्रव्यत्यागो यागः। तत्र देवतायाः यागस्वरूपनिरूपकत्वेन यागाङ्गत्वं वर्तते। तदुक्तं यागस्य द्वे रूपे द्रव्यं देवता च इति। एवञ्च ईश्वरस्य देवतारूपत्वेन कर्मशेषत्वं सिद्ध्यति। कर्मणः स्वर्गादिफलजनकत्वं, कर्मणः क्षणिकत्वात् कथं कालान्तर्भावी फलजनकत्वम् इत्युक्तौ तदन्यथानुपपत्य अवान्तरव्यापारत्वेन अपूर्वं परिकल्प्य निर्वाहः कृतः इति तु सामान्यतः वयं जानीमः। कथं तर्हि कर्मणः फलजनकत्वं? जडत्वात् कर्मणः इति चेत् वचनबलात् अङ्गीक्रियते। यथा ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यादि वाक्यैः यागस्वर्गयोः साध्यसाधनभावः श्रुतः। तेन यागादिकर्मणः एव स्वर्गादिफलजनकत्वं गम्यते। ज्योतिष्ठोमः स्वर्गसाधनम् इति वेदवाक्येन साध्यसाधनभावः बोधितः। तत्र ईश्वरप्रसादात् स्वर्गः इत्यत्र किमपि
ವಿಶಿಷ್ಯಂ ವಚನಂ ನ ಶ್ರೂಯತೆ. ಕಿಂತು ಯಾಗಸ್ವರ್ಗರೂಪ ಸಾಧ್ಯ ಸಾಧನ ಭಾವ ಬೋಧಿತತ್ವಾತ್ ತದ್ ಅನ್ಯಥಾನುಪಪತ್ತಿ ಪ್ರಸೂತ ಅರ್ಥಾಪತ್ತಿ ಪ್ರಮಾಣೇನ ವೇದವಾಕ್ಯಸ್ಯ ಪ್ರಾಮಾಣ್ಯ ನಿರ್ವಹಣಾರ್ಥಂ ತದ್ ಅಬಾಧಿತತ್ವ ಸಿದ್ಧ್ಯರ್ಥಂ ತದ್ ಅನ್ಯಥಾನುಪಪತ್ಯ ತತ್ರ ಅಪೂರ್ವಂ ಕಲ್ಪ್ಯತೆ. ತರ್ಹಿ ತೃಪ್ತಯೇವ ಏನಮಿಂದ್ರಃ ಪ್ರಜಾ ಪಶುಭಿಶ್ಚ ದರ್ಪಯತಿ ಇತ್ಯಾದ್ಯರ್ಥವಾದ ಬಲಾತ್ ಯಾಗಾರಾಧಿತ ದೇವತಾ ಫಲಂ ಪ್ರಯಚ್ಛತಿ. ಈಶ್ವರ ಏವ ಕರ್ಮಾಧ್ಯಕ್ಷಃ ಫಲದಾತ ಇತಿ ತು ವೇದಾಂತಾದಿ ಶಾಸ್ತ್ರಸಮ್ಮತಃ ಅಭಿಪ್ರಾಯಃ. ತತ್ರ ಮೀಮಾಂಸಕಾನಾಂ ಅಯಮಾಶಯಃ ಅಯಂಚ ಅರ್ಥವಾದಃ. ಐಂದ್ರ ದಧಿಯಾಗ ಸನ್ನಿಧೌ ಶ್ರೂಯಮಾಣಃ. ಅರ್ಥವಾದಾನಾಂ ಸ್ವಾರ್ಥೇ ಪ್ರಾಮಾಣ್ಯಂ ನಾಸ್ತಿ, ವಿಧೇಯ ಪ್ರಾಶಸ್ತ್ಯಾದಿಬೋಧಕತ್ವೇನ ಪ್ರಾಮಾಣ್ಯಂ ಇತಿ ನಿರ್ಣೀತಂ. ಯದ್ಯಪಿ ಅಯಂ ವಿಚಾರಃ ಇದಾನಿಂ ಉಪಸ್ಥಾಪಿತಃ ವಿಮೃಷ್ಟಶ್ಚ. ಅರ್ಥವಾದಾನಾಂ ಸ್ವಾರ್ಥೇ ಪ್ರಾಮಾಣ್ಯಂ ನಾಸ್ತಿ ಇತ್ಯುಕ್ತೌ ಸ್ವಾರ್ಥೇ ಸುತರಾಂ ಪ್ರಾಮಾಣ್ಯಂ ನಾಸ್ತಿ ನ, ಕಿಂತು ಸ್ವಾರ್ಥಃ ಕಶ್ಚನ ವರ್ತತೆ ಏವ, ಕಿಂತು ಪ್ರಕೃತವಿಷಯೇ ಅಯಮರ್ಥಃ ನ ಸಮನ್ವಿತೋ ಭವತಿ. ಅತಃ ಅರ್ಥವಾದಾನಾಂ ಲಕ್ಷಣಯ ಪ್ರಾಶಸ್ತ್ಯ ಅಪ್ರಾಶಸ್ತ್ಯಂ ಬೋಧ್ಯತೆ ಇತಿ ಮೀಮಾಂಸಕಾನಾಂ ಸಿದ್ಧಾಂತಃ. ಕುತಃ ಇತ್ಯುಕ್ತೌ ಸದಸದ್ರೂಪ ಸಿದ್ಧಾರ್ಥಬೋಧಕತ್ವಾತ್ ಅರ್ಥವಾದಾನಾಂ ಲಕ್ಷಣಯ ಪ್ರಾಶಸ್ತ್ಯ ಅಪ್ರಾಶಸ್ತ್ಯಾದಿ ಬೋಧಕತ್ವಂ ಇತಿ. ಕ್ವಚಿತ್ ಅರ್ಥವಾದಾನಾಂ ಸದ್ರೂಪ ಸಿದ್ಧಾರ್ಥಬೋಧಕತ್ವಂ, ಕ್ವಚಿತ್ ಅರ್ಥವಾದಾನಾಂ ಅಸದ್ರೂಪ ಸಿದ್ಧಾರ್ಥಬೋಧಕತ್ವಂ ಇತಿ. ಸದ್ರೂಪತ್ವಂ ನಾಮ ಅಬಾಧಿತತ್ವರೂಪಂ ಇತಿ, ಅಸದ್ರೂಪತ್ವಂ ನಾಮ ಬಾಧಿತಾರ್ಥಕತ್ವಂ. ಯಥಾ ವನಸ್ಪತೆಯ ಸತ್ರಮಾಸದ ಗಾವೋ ವೈ ಸತ್ರಮಾಸದ ಗ್ರಾವಾಣಃ ಪ್ಲವಂತೆ ಇತ್ಯಾದ್ಯರ್ಥವಾದಾ ಶ್ರೂಯಂತೆ. ತತ್ರ ಯೇ ಅರ್ಥವಾದಬೋಧಿತಾಃ ಅರ್ಥಾಃ ತೇ ಬಾಧಿತಾರ್ಥರೂಪಾಃ. ಯತಃ ಗ್ರಾವಾಣಃ ಪ್ಲವಂತೆ ವನಸ್ಪತೆಯ ಸತ್ರಮಾಸದ ಇತ್ಯಾದಯಃ ಯೇ ಅರ್ಥಾಃ ಸಂತಿ ತೇ ಲೋಕೆ ಬಾಧಿತಾಃ. ಕಿಂತು ಕ್ವಚಿತ್ ಅಬಾಧಿತರೂಪಾಃ ಅಪಿ ಭವಂತಿ ಅರ್ಥವಾದಬೋಧಿತಾಃ ಅರ್ಥಾಃ ಸಿದ್ಧಾರ್ಥಾಃ. ಯಥಾ ಅಗ್ನಿರ್ಹಿಮಸ್ಯ ಭೇಷಜಂ ಇತ್ಯಯಂ ಅರ್ಥವಾದಃ. ಅಗ್ನಿಃ ಶೀತಬಾಧಾ ನಿವಾರಕಃ ಇತ್ಯಯಂ ಅರ್ಥಃ ಲೋಕೆ ಅಬಾಧಿತಃ. ಅತಃ ಕ್ವಚಿತ್ ಸದಸದ್ರೂಪ ಸಿದ್ಧಾರ್ಥಬೋಧಕತ್ವಾದ್ ಅರ್ಥವಾದ ಸಾಮಾನ್ಯೇನ ಪ್ರಾಶಸ್ತ್ಯ ಲಕ್ಷಣ ಯಸ್ಯ ಸನ್ನಿಧೌ ಶ್ರೂಯತೆ ವಿಧೇಯ ಕರ್ಮಣಃ ಪ್ರಾಶಸ್ತ್ಯಸ್ಯ ವಾ ಅಥವಾ ನಿಷೇಧ ಸನ್ನಿಧೌ ಶ್ರೂಯಮಾಣ ಅರ್ಥವಾದಾನಾಂ ನಿಷೇಧ್ಯ ಅಪ್ರಾಶಸ್ತ್ಯಸ್ಯ ವಾ ಬೋಧಕತ್ವೇನ ಪ್ರಾಮಾಣ್ಯಮಿತಿ. ಯಥಾ ಕ್ವಚಿತ್ ಅರ್ಥವಾದಾನಾಂ ಅರ್ಥನಿರ್ಣಾಯಕತ್ವಮಪಿ ಸರ್ವತ್ರಾಪಿ ಅರ್ಥವಾದಾನಾಂ ಪ್ರಾಶಸ್ತ್ಯಬೋಧಕತ್ವಮೇವ ಇತಿ ನ. ಯತ್ರ ಅರ್ಥವಾದಾನಾಂ ಸನ್ನಿಧೌ ಶ್ರೂಯಮಾಣಾನಾಂ ವಿಧಿಸನ್ನಿಧೌ ಶ್ರೂಯಮಾಣಾನಾಂ ಪ್ರಾಶಸ್ತ್ಯಂ ಬೋಧ್ಯತೆ ತತ್ರ ಅರ್ಥವಾದಃ ಇತಿ ವ್ಯವಹಾರಃ. ಯತ್ರ ತು ಅರ್ಥನಿರ್ಣಾಯಕತ್ವಂ ಅಂಗೀಕ್ರಿಯತೆ ತತ್ರ ವಾಕ್ಯಶೇಷಃ ಇತಿ ವ್ಯವಹಾರಃ. ಕ್ವಚಿತ್ ಅರ್ಥವಾದಬಲಾತ್ ಅರ್ಥನಿರ್ಣಯಃ ಸ್ವೀಕ್ರಿಯತೆ. ಯಥಾ ಪ್ರತಿಷ್ಠಂತೆ ಹವಾಯ ಏತಾ ರಾತ್ರಿರುಪಯಂತಿ ಇತ್ಯಾದೌ ರಾತ್ರಿಸತ್ರ ಆಖ್ಯ ಸತ್ರಸನ್ನಿಧೌ ಅಥವಾ ಯಾಗವಿಶೇಷಸನ್ನಿಧೌ ಶ್ರೂಯಮಾಣ ಅರ್ಥವಾದೇನ ಅಸ್ಯ ಪ್ರತಿಷ್ಠಾರೂಪಂ ಫಲಂ ಇತ್ಯಂಗೀಕ್ರಿಯತೆ. ತತ್ರ ಪ್ರಾಶಸ್ತ್ಯಮಿತಿ ನ, ತತ್ರ ಅರ್ಥನಿರ್ಣಾಯಕತ್ವಂ. ಅಥವಾ ತತ್ರ ತೇಜೋ ವೈ ಘೃತಂ ಇತ್ಯಾದಿ ವಾಕ್ಯಶೇಷಬಲಾತ್ ತತ್ರ ಅರ್ಥನಿರ್ಣಯಃ ಕ್ರಿಯತೆ. ತತ್ರ ಅರ್ಥವಾದಃ ವಾಕ್ಯಶೇಷಃ ಇತಿ ಅಯಂ ವಿಭಾಗಃ ಅರ್ಥನಿರ್ಣಾಯಕತ್ವೇ ವಾಕ್ಯಶೇಷಃ ಪ್ರಾಶಸ್ತ್ಯಬೋಧಕತ್ವೇ ಅರ್ಥವಾದಃ ಇತಿ. ಯಥಾ ಇದಾನಿಂ ವಿಚಾರಃ ಆಗತಃ ಸ ಏಷ ಯಜ್ಞಾಯುಧಿ ಯಜಮಾನಃ ಅಂಜಸಾ ಸ್ವರ್ಗಂ ಲೋಕಂ ಯಾತಿ ಇತಿ. ಯದ್ಯಪಿ ಯಜ್ಞಾಯುಧಿ ಯಜಮಾನಃ ಇತಿ ತತ್ರ ಯಜ್ಞಾಯುಧಾನಾಂ ಸೃಕ್ಸೃವಾದೀನಾಂ ತತ್ರ ಸ್ಥಾಪನಂ ಕ್ರಿಯತೆ. ಅನಂತರಂ ಇದಂ ವಚನಂ ಶ್ರೂಯತೆ ಸ ಏಷ ಯಜ್ಞಾಯುಧಿ ಯಜಮಾನಃ ಅಂಜಸಾ ಸ್ವರ್ಗಂ ಲೋಕಂ ಯಾತಿ ಇತ್ಯಯಮರ್ಥಃ ಪ್ರತ್ಯಕ್ಷಬಾಧಿತಃ ಇತಿ. ತಸ್ಯ ನಿರ್ವಚನಂ ಭಾಷ್ಯೆ ಏವಂ ಕೃತಂ. ಯದ್ಯಪಿ ಯಥಾಶ್ರುತಃ ಅರ್ಥಃ ಅತ್ರ ನ ಪ್ರಾಮಾಣಿಕಃ, ಕಿಂತು ಅಸ್ಯ ತಾತ್ಪರ್ಯಂ ಅನ್ಯತ್ರ ವರ್ತತೆ. ಯಜ್ಞಾಯುಧಿ ಯಜಮಾನಃ ಇತ್ಯತ್ರ ಯಜ್ಞಃ ಇತ್ಯಸ್ಯ ಯಜ್ಞಜನ್ಯಂ ಅಪೂರ್ವಂ ಗೃಹ್ಯತೆ. ಯಜ್ಞಃ
नाम यज्ञजन्यम् अपूर्वम् आयुधं साधनं यस्य सः यज्ञायुधि यज्ञजन्यम् अपूर्वं वर्तते आत्मनि यजमानात्मनि वर्तते अतः यज्ञायुधि यजमानः इत्यनेन यज्ञजन्य अपूर्व आश्रयः यः जीवात्मा वर्तते सः स्वर्गं लोकं याति सः स्वर्गरूपं फलं भुङ्क्ते स्वर्गफलभाग् भवति इति विचारः तत्र अर्थवादविचारे इदानीं विमृष्टः एवञ्च अतः इदं स एष यज्ञ स एवैनम् इन्द्रः प्रजया पशुभिश्च तर्पयति अवश्यम् इति इदं प्रमाणभूतं न भवति यदि यागाराधिता देवता अथवा ईश्वरपदवाच्यः शक्तिविशेषः फलदाता इत्यङ्गीक्रियते तर्हि कलञ्जभक्षण ब्राह्मणहननादौ कर्मणामेव निषेधः श्रूयते तत्र न कलञ्जं भक्षयेत् ब्राह्मणो न हन्तव्यः इत्यादिना तत्र तु तादृशनिषिद्धकर्मणामेव नरकजनकत्वं श्रूयते तत्र देवतासम्बन्धः अङ्गतयापि नास्ति यथा यागे अङ्गत्वेन देवतासम्बन्धः वर्तते यागाख्ये कर्मणि किन्तु कलञ्जभक्षण ब्राह्मणहनन इत्यादि निषिद्धे कर्मणि देवतायाः अङ्गत्वमपि नास्ति एवञ्च यदि स्वर्गादि इष्टफलदाता ईश्वरः स्यात् तथैव नरकादि अनिष्टफलदातृत्वमपि तस्यैव वक्तव्यम् तच्च अनिष्टं यागादौ तु शेषतया देवतासम्बन्धः श्रूयते चेदपि निषिद्धे कर्मणि देवतासम्बन्धः नास्त्येव साक्षात् कर्मणः एव फलजनकत्वं तत्र च श्रुतिवचनमेव प्रमाणं स च वैदिकः शब्दः चेतनः एवम् अन्यत्र ईश्वरशब्देन व्यवह्रियमाणेन परमात्मना अधिष्ठितः अयमत्र मीमांसकानां विशेषः यथा अयं विचारः भट्टपादैः तन्त्रवार्तिके ग्रहैकत्वादिकरणे प्रासङ्गिकरूपेण विमृष्टः यथा ग्रहं सम्मारष्टि इत्यत्र ग्रहगतम् एकत्वं विवक्षितन्न वा इति प्रश्ने कस्य विवक्षा पुरुषस्य उत वेदस्य इति चेत् वेदस्य इति वक्तव्यं शब्दरूपस्य वेदस्य विवक्षा इति कथं सङ्गच्छते इति विचारसन्दर्भे भट्टपादैः एवम् अभिहितं ऋग्वेदादिसमूहेषु क्षेत्रज्ञाये प्रतिष्ठिताः तेषां वा अयमभिप्रायः स्याद्विवक्षा अविवक्षयोः इति ऋग्वेदादिसमूहेषु क्षेत्रज्ञाः ये प्रतिष्ठिताः तेषां वा इयं विवक्षा वा अविवक्षा वा इति महाभौतिकदेहस्था यथात्मानः सचेतनाः कंचिदर्थं विवक्षन्ति न विवक्षन्ति चापरं तेषाम् अन्तर्गतापीच्छा तद्वाक्यार्थविचारिभिः ज्ञायते शब्दशक्त्यैव स्फुरन्तीव बहिस्थिता देहभेदप्रकारश्च कर्मशक्तिवशानुगाः प्रकृत्यारम्भवैचित्र्या दृश्यन्ते परमात्मनां तथा व्योमशरीरोऽपि परमात्मा श्रुतौ श्रुतः इज्यते वारिणा नित्यं यः कं ब्रह्मेति चोदितः इति तथा व्योमशरीरोऽपि परमात्मा श्रुतौ श्रुतः इज्यते वारिणा नित्यं यः कं ब्रह्मेति चोदितः इति व्योमशरीरः अयं श्रुतौ श्रुतः परमात्मा इत्युक्तं व्योमशरीरः इत्यनेन ज्ञायते तस्य स्थूलम् अथवा मूर्तरूपं शरीरं नास्ति इति यतः आकाशलिङ्गम् इति कथ्यते आकाशलिङ्गम् इत्युक्तौ यस्य मूर्तलिङ्गं नास्ति तादृशं स्वरूपम् इत्येव अर्थः बाणलिङ्गम् इति कथ्यते अथवा ईश्वरलिङ्गम् अन्यत्र यत् लिङ्गस्वरूपं कथ्यते तद्वत् आकाशलिङ्गम् इति किञ्चित् स्वरूपं नास्ति तद्वत् व्योमशरीरम् इति कथनेन तस्य मूर्तं शरीरं नास्ति अतएव इज्यते वारिणा नित्यं यः खं ब्रह्मेति चोदितः खं ब्रह्म आकाशं ब्रह्म इति तत्र यथा सन्ध्यायाम् अयं मन्त्रः पठितः आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सु वरुम् इत्यादिना अथवा आकाशशरीरं ब्रह्म इत्यादिना श्रुतिचोदितः यः अर्थः अत्र इज्यते वारिणा नित्यं यः खं ब्रह्मेति चोदितः इति सूचितं
ರೂಪಸ್ಪರ್ಶಾದಯೋ ಯೇಪಿ ಮಹಾಭೂತಗುಣಾ ಸ್ಥಿತಾಃ ಪ್ರತ್ಯೇಕಮಾತ್ಮನಾಂ ತೇಪಿ ದೇಹಾಃ ಸಂಭೋಗಹೇತವಃ ಶಬ್ದಬ್ರಹ್ಮೇತಿ ಯಚ್ಚೇದಂ ಶಾಸ್ತ್ರಂ ವೇದಾಖ್ಯಮುಚ್ಯತೆ ತದಪ್ಯಧಿಷ್ಠಿತಂ ಸರ್ವಂ ಏಕೇನ ಪರಮಾತ್ಮನಾ ಇತಿ. ಶಬ್ದಬ್ರಹ್ಮೇತಿ ಯಚ್ಚೇದಂ ಶಾಸ್ತ್ರಂ ಶಬ್ದಸ್ವರೂಪಮೇವ ದೇವತಾ ತದಪ್ಯಧಿಷ್ಠಿತಂ ಸರ್ವಂ ಏಕೇನ ಪರಮಾತ್ಮನಾ ಇತ್ಯುಪಸಂಹೃತಂ. ಶಬ್ದಃ ಏಕೇನ ಪರಮಾತ್ಮನಾ ಅಧಿಷ್ಠಿತಃ ಇತಿ ಕಥನೇನ ಶಬ್ದಸ್ವರೂಪಃ ಈಶ್ವರಃ ಅಥವಾ ಶಬ್ದಸ್ವರೂಪಿಣಿ ಸ್ವರೂಪಾ ದೇವತಾ ಇತಿ ತಸ್ಯ ದೇವತಾ ಈಶ್ವರಸ್ವರೂಪಂ ಸೂಕ್ಷ್ಮರೂಪೇಣ ಭಟ್ಟಪಾದಾನಾಂ ಯದ್ಯಪಿ ಆಕಾಶ ಅಧಿಷ್ಠಾನ ಇತಿ ಭೇದಃ ವರ್ತದೆ, ಕಿಂತು ತೇನೈವ ರೂಪೇಣ ಯಥಾ ಅನ್ಯತ್ರ ಈಶ್ವರಃ ಇತಿ ಪೃಥಕ್ ಪ್ರತಿಪಾದಿತಃ ಸಹ ಕ್ಷೇತ್ರಜ್ಞಃ ಇತ್ಯುಕ್ತೌ ಅಯಮೇವ ಅರ್ಥಃ. ಯಥಾ ಅನ್ಯತ್ರ ಈಶ್ವರಃ ಇತಿ ಪೃಥಕ್ ಅಂಗೀಕೃತಃ ಸಹ ಶಬ್ದಬ್ರಹ್ಮೇತಿ ಯಚ್ಚೇದಂ ಇತ್ಯಾದಿನ ಸಹ ಸತ್ಯಂ ಸತ್ಯಂ ತದಪ್ಯಧಿಷ್ಠಿತಂ ಸರ್ವಂ ಏಕೇನ ಪರಮಾತ್ಮನ ವೇದಃ ತದೇವ ಅತಃ ತದತಿರಿಕ್ತಃ ನಾಸ್ತಿ ಇತ್ಯರ್ಥಃ. ಅತ ಏವ ತದತಿರಿಕ್ತಃ ಇತ್ಯುಕ್ತೌ ಯೋಪಿ ವ್ಯೋಮಶರೀರೋಪಿ ಇತ್ಯಾದಿನ ವ್ಯೋಮಶರೀರೋಪಿ ಶ್ರುತೌ ಪರಮಾತ್ಮ ಶ್ರುತೌ ಶ್ರುತಃ ಶ್ರುತೌ ಯಃ ಶ್ರುತಃ ಪರಮಾತ್ಮ ಸಹ ವ್ಯೋಮಶರೀರಃ ಸಹ ಶಬ್ದವ್ಯಾಪಿ ಇತ್ಯರ್ಥಃ. ತದೇವ ಅಯಮೇವ ಅರ್ಥ ಇದಾनीं ವಿವಕ್ಷಿತಃ. ಅಯಮೇವ ಅತ್ರ ವಿವಕ್ಷಿತः. ಈಶ್ವರः ನಾಸ್ತಿ ಸತ್ಯಂ ಈಶ್ವರः ನಾಸ್ತಿ ಇತಿ ಮೀಮಾಂಸಕಾನಾಂ ನ ಅಭಿಪ್ರಾಯः, किन्तु ईश्वरस्वरूपं किम् इत्यत्रैव इदानीं विवक्षा. अतएव उक्तं तथा ऋग्वेदादयो देहाः प्रोक्ता येऽपि पृथक् पृथक् ऋग्वेदादयो देहाः इति. अतः भोग्यत्वेनात्मनां तेऽपि चैतन्य अनुगताः सदा तेषां चान्तर्गतेच्छानां वाक्यार्थप्रतिपादने विवक्षा वा अविवक्षा वा ज्ञायते शब्दशक्तितः. विधिशक्त्या गृहीतं यत् तत्सर्वं हि विवक्षितं तथैव तु परित्यक्तं व्याख्येयमविवक्षितं शब्दब्रह्मात्मनोऽप्येवं सर्ववेदानुसारिणः. शब्दब्रह्मात्मनोऽप्येवं सर्ववेदानुसारिणः विवक्षा वा अविवक्षा वा वक्तव्या विधिशक्तितः अनाधिनिधनेऽप्येवं वेदे वेदार्थगोचरे इति तत्र उपसंहृतम्. एवम् ईश्वरस्य अथवा भगवदस्तित्वस्य प्रकारान्तरेण अंगीकारः अत्र दृश्यते. अर्थवादादिकरणे तु मा भूत् तन्महावाक्यम् इत्याक्षिप्य उक्तं सत्यं विनापि तेन इति. यो नाम वेदस्य कर्ता स्यात् स एव पर्यनुयुज्येत. लघुनोपायेन सिद्धे किं महावाक्यमाश्रयसि इति तदभावान् न पर्यनुयोगः इत्युक्तं. तेन ईश्वरकर्तृकः वेदः इति मीमांसकानाम् असम्मतः इति सूचितं भवति. यदि कश्चन कर्ता स्यात् इति वचनेन नवमाध्याये देवतादिकरणे देवतायाः विग्रहवत्वं निराकृतम्. आनुपूर्वी विशिष्ट शब्दरूपा देवता इति सिद्धान्तितं. तथा च मीमांसकमते ईश्वरः इति अतिरिक्तः नास्ति. ईश्वरस्थानीयः यज्ञ एव ईश्वरकार्यकारित्वात्. श्रौतस्मार्तादि अनुष्ठानेऽपि पठ्यते काण्डद्वयोपपाद्याय कर्मब्रह्मस्वरूपिणे स्वर्गापवर्गदात्रे च यज्ञेशाय नमो नमः इति तेन यज्ञाख्यः ईश्वर एव सम्मतः. यज्ञेशाय नमो नमः यज्ञ एव यज्ञाख्यः ईश्वरः. जडत्वात् कर्मणां कथं फलसाधनत्वम् इति न चिन्तनीयं. परमात्माधिष्ठितवेदबोधितत्वात् तत्रापि कश्चन शक्तिविशेषः वर्तते. कर्मजन्येन शक्तिस्वरूप अपूर्वेण कालान्तरभावि फलं प्रति यागः कारणं भवति इति वेदप्रामाण्यवशात् अङ्गीकर्तव्यः. यथा अनेन औषधपानेन अयं ज्वराख्यरोगविशेषः नश्यति इति आयुर्वेदवचनानुसारेण तस्य औषधपानेन तस्य निर्दिष्टस्य रोगस्य नाशे प्रत्यक्ष अनुभूते सति तस्मिन् औषधद्रव्यविशेषे कश्चन शक्तिविशेषः वर्तते इति निर्णीयते. तत्र औषधस्य
चेतनत्वं वा जडत्वं वा इति विचारो नास्ति। अस्मिन् शक्तिर्नास्ति इति वक्तुं न शक्यते अनुभवविरोधात्। तद्वत् वेदबोधितकर्मणामपि फलजनकत्वशक्तिः वर्तते इति अङ्गीकर्तव्यं। ततश्च सृष्टिस्थित्यादिकर्तृत्वेन सकलप्रपञ्चस्य अध्यक्षः ईश्वररूपी यज्ञ एव इति न मीमांसकमते पूर्वापरविरोधः। एवं शब्दमात्रेण भेदः इति शास्त्रान्तरविरोधोऽपि नास्ति इति शम्।